यस्मिन् सर्वभूतं प्रधानं तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वः निवजन्नं मनोख्य निनीयते विषु विवजिन इव हत्वर्तिष्ठं जरञ्जन्भीष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरि ओम सहस्रशीर्षा गुरुखा सहस्राक्षः सहस्रपातः स भूमिभुं सर्वतः सपटवाततिष्ठं दशाङ्गुलं गुरुख अवेदगुं सर्वं जतभूतं जतभाव्यम् उतामकेतौ शेषानो यदनेनातिरोहति एतावानस्य महिमातो जाया च पुरुषपादौ च विश्वभूतानि त्रिपादश पतन्ति त्रिपादूरम् उदत्पुरुषपादौ शेहा भवत् पुनः